प्रकारकत्वम् आक्षेपालङ्कारेण दर्शयति किं बहुना इति। ये आक्षेपालङ्कारः किं भवति? किं बहुना, किं बहुना, ये आक्षेपालङ्कारः। जी। जी, अग्रे पठतु। सकल चिदचित प्रपंच एव महाविभूतिः परब्रह्मणः महदैश्वर्यम् हम्म। महासंविद इति। महच्छब्दः संविदादिषु त्रिषु अपि संबध्यते। ततश्च तस्य तस्य भाषा सर्वमिदं विभाति इति श्रुतेः सकल प्रपंचावभाषक महासंविद्रूपा एतस्यैवानन्दस्यान्यानि भूतानि मात्राम् उपजीवन्ति इति श्रुतेः सकल प्रपंच वैषयिक आनंद शीकर नीकर समुद्र आयमाण परमानंद रूपा तथा ही ताम समाश्रित्य संतोन्ये सा सतः सति इति शिवशास्त्रोक्तरीत्या घटः सन् पटः सन् इत्यादि रूपेण सर्वप्रपंचानुविध्य महासत्तारूपा च इत्यर्थः। अत्र शङ्का क्रियते, ननु स्वरूपं च गुणश्च इति कथमभिन्नत्वेन गुणरूपत्वाद् इत्याशङ्क्याः तद्व्यतिरेकेण। स्वरूपं भवति स्वरूपम् एव, गुणः भवति गुण एव। तत्र स्वरूपा यद्यपि स्वरूपं गुणेन विशिष्यते, ये कति भवन्ति जाति क्रिया संबंध समवाय, जाति क्रिया क्रिया गुण संबंध समवाय, ये कति सन्ति? षट् षट्। जाति क्रिया गुण संबंध, जाति क्रिया गुण संबंध समवाय, एक अन्यत् अन्यत् किमपि भवति षष्ठः। कस्य क्रमः अस्ति स्वामिचरणः? ये जाति क्रिया, जाति गुण क्रिया संबंध समवाय विशेषः। ये षड्भिः गुणेषु गुणश्च स्वरूपं गुणश्च इति कथम अभिन्नत्वेन गुणैकरूपत्वात् गुणैकरूपत्वात् इत्याशङ्क्याः। गुण स्वरूप गुणयोः अभेदेन तद्व्यतिरेकेण इति गुणगुणे मध्ये तत्र समवाय संबंध भवति स्वामिचरणः। जी, गुण गुण क्रिया गुण संबंध समवाय विशेष इति षड्भिः किं भवति? समवाय निरूपणं भवति पदार्थस्य। जी स्वामी। ब्रह्म ही स्वमात्र प्रकाश ज्ञप्तिरूपं निर्विकारं तस्य ही सर्वज्ञत्व सर्वकारणत्वादि शक्ति अपेक्षम इत्यर्थः। तद्व्यतिरेकेण मूले यत् प्रोक्तं तद्व्यतिरेकेण परब्रह्मणः तत् जगजन्मादि हेतुत्वम् और निग्रहानुग्रह कारित्वं परब्रह्मणः न सिद्ध्यन्ते। तत्कथं? तद्व्यतिरेकेण ब्रह्म ही स्वभाव प्रकाश ज्ञप्ति रूपं निर्विकारम् स्वमात्र प्रकाश ज्ञप्ति रूपम तस्य सर्वज्ञत्व सर्वकारणत्वादिकं शक्त्यपेक्षम इत्यर्थः। तो सर्वज्ञत्व शक्ति और सर्वकारणत्वादि तत्र शक्ति अपेक्षम, तत्र ब्रह्मणि शक्ति शक्ति शक्त्या एव सर्वज्ञत्वं सर्वकारणत्वादिकं भवति, नो चेत् स्वमात्र प्रकाश ज्ञप्ति रूपं निर्विकारम्। तत्र स्वप्रकाशात्मकत्वं ज्ञप्तिमात्र रूपम और स्वसंविदाकारत्वं तत्र साधितम्। एवं प्रभारूपायाः ये नैयायिकमति स्वप्रकाशात्मकत्वं साध्यते, तत्र अन्य स्वप्रकाशात्मकत्वम् अन्यथानुपत्तिः एकः पक्षः, अपरः दृष्टवैषम्यम् इत्यन्यः पक्षः। नैयायिकानां कः पक्षः? सर्वमहाभागा स्वप्रकाशत्वे आचार्य। जी। अरे स्वप्रकाशत्वं तद् परेण अप्रकाशत्वमेव स्वप्रकाशत्वं भवितुमर्हति। तर्हि ज्ञानस्य अन्यथानुपत्ति। हाँ, अन्यथानुपपत्तिरेव। यतोहि ज्ञानस्य परप्रकाशत्वं तत्र न स्वीक्रियते, अनुव्यवसायेन ज्ञानेनैव ज्ञानान्तरस्य गृह्यते। यद्यपि
स्वयं प्रकाशता के तत्र नैयायिक मते नास्ति एव No, स्वयं you, ज्ञानं you, न भवति सत्यं सप्रकाशत्वं तत्र नाङ्गीक्रियते ज्ञानस्य ज्ञानम् अनुव्यवसायरूपं भवति तेन पूर्वज्ञानं प्रकाश्यते ज्ञानं परप्रकाश्यमेव दृष्टवैषम्यः दृष्टवैषम्यम् इति अद्वैतिनां पक्षः। एवम् सर्वगतत्वं सर्वव्यापकत्वम् एवं प्रभारूपायाः शक्तेः व्यापकत्वाभावे प्रभावतः परब्रह्मणः तमतिलङ्घ्य देशान्तरव्यापना योगात्। एका युक्तिः दीयते ब्रह्मणः तत्र ब्रह्मणः जगजन्मादिहेतुत्वं निग्रहानुग्रहकारित्वाभावे एका युक्तिः दीयते। अपरा युक्तिः वर्तते यद्वा सर्वगतत्वं सर्वत्र गतिमत्वम्। अत्र सर्वगतत्वम् इत्यनेन सर्वत्र गतिः, तत्र गतिः नाम यथा इन्द्रो मायाभिः पुरुरूपय्यते इत्यस्य व्याख्यानावसरे व्याख्यातृभिः एवं प्रोक्तम्। इन्द्रः बहुषु यज्ञेषु आहूतः इन्द्रः मायाभिः बहुरूपान् धृत्वा तत्तत् यज्ञेषु प्रतियज्ञे इन्द्ररूपेण तत्र उपतिष्ठते। गतिमत्वं परब्रह्मणः शिवस्य कामिकादिवचनेषु। पूजायाम् आवाहन विसर्जन कालयोः हृदयद्वादशान्तादिस्थानेषु गतिमत्वम्। चर इत्यस्य येन अस्माकं कक्षायां तन्त्रसारः अधीतं स जानाति उच्चारः किं भवति। ये उच्चारः वैखर्यां जिह्वाग्रे वर्णानां स्पर्शः उच्चारः न भवति आगमिकानां गृहे। मूलकन्दनाभि हृदयकण्ठ तालु नाभि तालु भ्रूमध्य द्वादशांत भ्रूमध्य और भ्रूमध्य ललाट सहस्रार द्वादशांतादि स्थानेषु वृत्तेः उच्चारणम् उपरि गतिः भवति उच्चारः। तो तत्रैव सर्वगतत्वं सर्वगतिमत्वम्। वैदिकाः यद्यपि ससर्वगः ये किं वर्तते आकाशवत् सर्वगतश्च नित्यः इत्येव आकाशवत् तत्र व्यापकत्वं सर्वगतः। अन्यत् वर्तते सपर्यगात् शुक्रमकायम् अभ्रणमस्नाविरग्वं शुद्धमपाप विद्धं तविर्मनीषी परिवो स्वयं भूर्याधा तथ्यतो अर्थान् व्यददात् शाश्वतीभ्यः समाप्य अस्मिन् सपर्यगात् इत्यत्र गत्यर्थं धातुः यद्यपि वर्तते तथापि सर्वव्यापकत्व निसर्गतः तत्र तात्शिल्ये सर्वपर्यगात् सर्वत्र विद्यमानत्वात् सर्वव्यापकत्वात्। द्वितीये अर्थे सर्वगतत्वं सर्वगतिमत्वं मूलम् आरभ्य और सहस्रार द्वादशान्त पर्यन्तम् अस्य गतिर्विद्यते तस्मिन् सर्वम् अन्तर्भूतम्। प्रसिद्धं हि पूजायाम् आवाहन विसर्जन इत्यादि कालयोः हृदयद्वादशान्तादिस्थानेषु गतिमत्वं परब्रह्मणः शिवस्य कामिकागमे एवं तस्य हृदयात् स्वहृदयात् आहूय लिङ्गविग्रह तत्र किं भवति मण्डले तत्र मण्डले स्वशरीरे शक्तिशरीरे गुरुशरीरे एतेषां षडध्वरूपिणः परमेश्वरस्य आवाहनं वर्तते। तो तत्र सम्पूर्णं व्यापनोति गतिमत्वं। प्रसिद्धं च भक्तानुजिगीक्षया अपि गतिमत्वं वर्तते। ये किं वर्तते गतिमत्वं हा कहते हाथी सुना और थी कहते गजराज। तो यद्यपि ब्रह्मणः परब्रह्मणः नारायणस्य सर्वगतत्वादि अत्र न स्वीकृतं भागवतानां मते तथापि वैकुण्ठात् त्वरया आगच्छति। यदि भगवान् वैकुण्ठं विहाय गजत् परित्राणाय यदानीम् आगच्छति तत्र सर्वगतत्वं पूर्वमेव स किं वर्तते अत्यतिष्ठत् किं अन्यान् अत्येति तिष्ठत् तस्मिन् नपो मातरे सर्वान् अत्येति अतितिष्ठति। स भगवान् गजे विवर्तते ग्राहे विवर्तते
गरुड़े विवर्तते वैकुंठे विवर्तते यस्मिन् जले ये युद्धं भवति स्म तत्रापि वर्तते। तो किन्तु तत्र गज उद्धारणाय यत् अवतारः भवति गजा तत्र अवतरति तत्र भगवतः सर्वव्यापकत्वं तत्र न भवति। नृसिंहावतारे सर्वव्यापकत्वं भवति। स्कन्धादौ तत्र स्तम्भेऽपि भगवतः व्याप्तिः आशङ्क्यते हिरण्यकशिपुना, किन्तु प्रह्लादेन तत्र प्रह्लादस्य परित्राणाय तत्र आविर्भवति। किन्तु गजराजप्रसङ्गे तत्र वैकुण्ठादागच्छति, तत्र मन्ये तत् कश्चित् रूपकम् अपि एवं भवति यद् भगवत् सदैव सा त्वरा क्व गता हरि, त्वरया भगवान् भक्तान् परित्रातुं गच्छति। एवं शैवागमिकेषु शिवलीलासु अपि बहु प्रसिद्धं। परब्रह्मणः भक्तान् जिगीक्षतया तत्र तत्र गतिमत्वं पिनाकं विप्रदागयि इत्यत्र स्तुतिः वर्तते। पिनाकं विप्रदागहि किं परमे वृक्षवायुधन्निधाय कृत्तिं वसान आचर पिनाकं विप्रदागहि। तो ये केवलं ये अत्र विधिलिंगम वर्तते आशीषा। क्यों जी शिवमणि जी? तो प्लीज कंटिन्यू। हाँ, ये व्यत्यय तत्र लडर्थे लिंग इत्यपि वेदेषु प्रसिद्धम्। जी परमे वृक्षवायुधन्निधाय परमे वृक्ष परमवृक्षः भवति श्मशाने एकाकी एकलः वृक्षः तस्मिन् आयुधं निधाय आयुधन्निधाय कृत्तिं वसान तापसवेशं धृत्वा बिभ्रद अविभ्रदग्रा आगहि। तो तत्रापि पिनाकं बिभ्रदागहि अर्थात तत्र संगोपितं पिनाकम् आयुधादीनि आयच्छ इति तत्र सर्वत्र गतिमत्वं झटिति भक्तानाम् अनुजिगृक्षया रक्षणार्थं पिनाकं बिभ्रदागहि इति श्रुतिरपि। यः श्रुतिः रुद्रप्रश्नं रुद्राध्यायः रुद्राष्टाध्यायी अपि अत्र उपनिषद्वत् एव भाव्यते। एकरुद्रोपनिषत् यद्वा नीलरुद्रोपनिषत् अस्य बहवः पर्यायाः सन्ति। अत एव अत्र श्रुतिषु पिनाकं बिभ्रदागहि इति ये श्रुतिः अर्थात् अस्य उपनिषद्वत् अस्य मन्त्राणाम् अर्थः कृतं भगवता भाष्यकारेण। अस्य उपरि यद्यपि तत् कृष्णयजुर्वेदीयानां कृष्णतित्तिरीयशाखायाः रुद्राध्यायस्य भाष्यं वर्तते, तथापि अध्येयम्। कदाचित् तदिदं भवता न वा? जी समझ लो। प्रसिद्धं च भक्तानुजिगृक्षा तत्र गतिमत्वं पिनाकं प्रयति सर्वगतत्वं इत्यस्य अर्थान्तर ऊहः। कामिके सर्वगस्य सर्वस्य कथम् आवाहनं कामिकादमे लिखितं तत्र शिव परम परम किम् एका परा पूजा इति नामधेयः शङ्करभगवत्पूज्यपादानां कृते हि वर्तते। तत्रापि एवं लिखितं पूर्णस्यावाहनं कुत्र सर्वाधारस्य चासनं शुद्धस्य पाद्यमर्घ्यं वा आचमनं क्व भवेदिह। एवं तत्र भगवतः सर्वव्यापकत्वे एव पाद्यार्घ्य आचमन आवाहनादिकं तत्र लिखितं। रामावतरणेऽपि वद ऋषिः वाल्मीकिः ऋषिः पृच्छति जानौ ताते कहो तुम्हें दिखाऊं ठाऊ ठाऊ। ये बस यत्र भवान् न विद्यमानः तं स्थानं निर्दिश्यतां तत्र स्थानं प्रदर्शयिष्यामि। मोहि कहूँ कि रहूं कहाँ मैं पूछत सकुचाऊं सकुचाऊं जहाँ न हो ता देव कहूँ तुम्हें दिखाऊं। सर्वव्यापकत्व अर्थान्तरे सर्वव्यापकत्वम् एव अत्र गतिमत्वं सर्वगतत्वं सर्वव्यापकत्वं। द्वितीय पक्षे सर्वत्र गतिमत्वम्। तो एकः सर्वगः सर्वगस्य इत्येवं पक्षमुक्त्वा तद्वद् एकत्र चितिशक्तिव्यापकस्य न बाध्यते इति पृष्ठवतः ऋषीन् प्रति परमेश्वरेण आमूलाग्रस्थितात्वाग्रहेः अभिव्यक्तिर्यथा तरो। अग्नेः आमूलाग्रस्थिता अग्नेः सर्वव्यापकः सम्पूर्णं पृथिवीं व्याप्नोति जलतत्त्वं व्याप्नोति स्वयं च आकाशः
वायुश्च अग्निं व्याप्नोति एवं वह्ने यथा सर्वव्यापकः वह्निः सम्पूर्णं शमीवृक्षं व्याप्नोति एवं किन्तु तस्य काष्ठेभ्यः निर्मितेभ्यः अरण्याः मन्थनेन तत्र आविष्क्रियते एवमेव तद्वद् एकत्र चित्शक्तिर्व्यापकस्य न बाध्यते इत्येकं पक्षम् उक्त्वा पुनः पक्षद्वयम् उक्तं यथात्मा यथात्मनः तदनुद्वारा स्यातां गमागमौ तद्वदमन्त्रतनुद्वारा शिवस्येष्टौ गमागमौ आत्मतनुद्वारा गमागमौ तत्र योगिनां यथा सिद्धिर्भवति कायव्यूह नाम सिद्धेः तो कायव्यूह निर्माणेन योगिनः युगपत् एक एव समये अन्यत्रापि स्थातुं शक्नुवन्ति एकः योगी कैदारे स्थितः स एव अन्येन कायव्यूहेन द्वितीयं शरीरं निर्माय स एव रामेश्वरेऽपि स्थातुं अवलोक्यते जनैः तो एवमेव शिवस्य सर्वगतत्वं गति इति पक्षं सर्वगतत्वं गति इति पक्षम् आदाय सर्वगतत्वम् एवमपि सिद्ध्यते शिवस्य इष्टौ गमागमौ अचिन्त्यशक्तियुक्तत्वाद् व्यापको अव्यापकश्च सः तो अचिन्त्यशक्तियुक्तत्वात् परमेश्वरस्य या शक्तिः एकः ऐश्वर्यं नाम भवति अन्यथा कर्तुं तो परमेश्वरः सर्वव्यापकः एव परमेश्वरेण भवितव्यं तत्र अन्यत्र न स्यात् इति नियमयितुं न शक्यते परमेश्वरः यदा जीवः उपनिषत्सु वर्तते जीवः एकां शाखां परित्यजति स तु शुष्यति सा शाखा शुष्यति एवमेव परमेश्वरः यदि क्वचित् कस्मिंश्चित् स्थाने न स्थातुमर्हति स तु तत्र तस्य अनवस्थाने स तु स्वतन्त्रः सर्वव्यापकत्वं परमेश्वर सर्वव्यापकः एव स्यात् तत्र बाध्यतया सर्वव्यापकः न भवति किन्तु स्वरसतः अपि स्वभावतः एव निसर्गतः एव सर्वव्यापकः भवति तत्र शिवस्य अचिन्त्य खलु शक्त्यत्वात् युक्तत्वात् व्यापकः अपि भवति अव्यापकः अपि भवति कथं भवति शिवदृष्टिकारेण अत्र लिखितं तत्र यस्य शिवस्य अभिषेकादि समये अभिषेक व्यतिरिक्ते यस्य विग्रहस्य उपरि हस्तमपि न आदीयते प्रतिमायाः उपरि हस्तादिकं करादि दानं निषिद्धं शास्त्रेषु अर्चना उपासना शास्त्रेषु स एव शिवः पृथ्वीतत्त्वं व्याप्नोति तस्य उपरि निष्ठीव्यते पदा प्रहर्यते तो तत्र रुद्रापचारः कथं न भवति स्वामीचरणः शिवलिंगे एवमेव नियमः अस्ति वा? हाँ शिवलिंगे भी एवमेव नियमः शिवलिंगे चतुरंगुल परिमितम् उपरितः तत्र चूचुकं भवति ये शृंगी इत्यस्य मुखं तावत् उपरि भवितव्यम् किन्तु हस्तं शिवलिंगस्य उपरि न स्थाप्यते तस्य निर्मालादि अपसरणम् अपि दक्षाङ्गुष्ठेनैव क्रियते अच्छा स्वामीचरणः पञ्चामृतादिकं यत् अस्माभिः समर्प्यते स्नानात् तत्र स्नानार्थम् अपि शिवस्य उपरि हस्तं न देयम् इति शास्त्रे वर्तते शिवदृष्टिकारः तत्र ब्रूते तो अचिन्त्यशक्तित्वात् पृथिव्यां सर्वव्यापकः पृथिवीं न व्याप्नोति इति कः ब्रूते पृथिवीमपि शिवः व्याप्नोति शिवलिङ्गम् आवाहिते प्राणप्रतिष्ठादि पुरस्सरं तत्रापि व्याप्नोति किन्तु यत्र पृथिव्यां शिवलिङ्गस्य व्याप्तिर् यत्र पदा प्रहर्यते यत्र अपवित्रं निष्ठीवनादिकं क्रियते तत्र शिवः स्वात्मानं ततः न तत्र तस्मिन् स्थले न व्याप्नोति अत एव प्रोक्तं अचिन्त्यशक्तियुक्तत्वात् तत्र परमेश्वरस्य सर्वव्यापकस्य अवच्छेदिका अचिन्त्यशक्ति तत्र सर्वव्यापकत्वं सर्वव्यापकत्वम् अपि तस्य शक्त्या एव निर्णीयते अत एव स एव व्यापकः अव्यापकश्च अव्यापकः कथं विश्वोत्तीर्णत्वात् त्रेधा भवति शिवः यदि उपरि वायवीयसंहितावचनम् अनुसृत्य शिवः 35 तत्त्वान् व्याप्नोति
तर्हि तान् व्याप्य अपि स्थितः और तेभ्यः अतीतः सन्नपि स्थितः तान् व्याप्नुवानः अपि तेभ्यः अतीतः स्थितः केवलम् अतीतः स्थितः अध्वातीतो भवेत् शिव षडध्व प्रपंचम उत्तीर्णः प्रपंचोत्तीर्णः शिव षडध्वं षडध्व प्रपंचम व्याप्नोति षडध्व प्रपंचस्य षडध्व प्रपंचम व्याप्नोति तत्र व्यापकत्वम् ततो उत्तीर्णः व्याप्नोति और षडध्व प्रपंचम प्रपंचोत्तीर्णश्च प्रपंचम अत्येति च इति द्वितीयः स्थितिः तो तत्र व्याप्तः अपि भवति और तदुत्तीर्णः अपि भवति तृतीयः अव्याप्नुवानः अपि स्व सर्वव्यापकत्वात् तस्मिन् षडध्व प्रपंच अवच्छिन्नं स्थलं न व्याप्नोति किन्तु अध्वातीतः स्वात्मानं स्वप्रकाशात्मत्वेन व्याप्नोति एवं तत्कथं भवति अचिन्त्यशक्तियुक्तत्वात् परमेश्वरः व्यापकः अपि भवति अव्यापकः अपि भवति सतनुः तनुभिन्नो वा सर्वकृतत्व सर्वकृत सर्वगः शिवः सतनुः तनुभिन्नः अतनु शरीरी अपि भवति रुद्रप्रश्ने रुद्राध्याये नमस्ते रुद्रमन्यवा नमो हिरण्यबाहवे सैनान्ये दिशाञ्जपते तत्सर्वं शिवपुराण उक्तम् अन्यत्र लिङ्गपुराणादिषु आगमादिषु शिवस्य भगवतः ये अवताराः सन्ति तेभ्यः तेषां प्रसङ्गः रुद्राध्याय्याः एकैकस्मिन् मन्त्रे निगृहीतं वर्तते तद्वत् शिवः सतनुः अपि वर्तते नमः कपर्दिने व्युक्तकेशाय सहस्राक्षाय तत्मूर्तं रूपं भवति न वा जी स्वामी मूर्तं रूपं भवति कपर्दिने च व्युक्तकेशाय च जटावान् जटाधारी शिवः व्युक्तकेशः मुण्डितः शिवः एवं स भवति मूर्तः अमूर्तश्च भवति सतनुः तनुभिन्नः अमूर्तः सर्वकृत सर्वगः शिवः सर्वकृत तस्य सर्वकर्तृत्वं भवति विश्वादिकर्तृत्वं शिवस्य भवति विश्व अन्तर्भूते यत् कुलालादीनां घटादि निर्मापकत्वं यत् प्रसिद्धं तत्रापि किं तत् शिवेन क्रियते कुलालेन वा क्रियते इति वीप्सायां महार्थमञ्जरीकारः लिखति प्रतिभुवादमरण्यत्वादिवत् एव तस्य कुलालस्य घटकर्तृत्वं भवति तत्र शिरः कटी पृष्ठचालनादिविधौ तत्र चक्रचालनादिकं तत् आपाततः परमेश्वरेणैव क्रियते अत एव परमेश्वरस्य सर्वकर्तृत्वं सर्वगः शिवः सर्वव्यापकः शिवः यद्वा सर्वात्मना सर्वेषाम् आत्मत्वेन स्थित्यापि सर्वगः अत्र गा इत्यस्मिन् यदि गत्यर्थः न क्रियते व्यापको अर्थः क्रियते तर्हि सर्वगः नाम सर्वव्यापकः तत्र कस्मिंश्चित् प्रदेशे न्यूनातिरेका भावात् अत्र अधिकं वर्तते यत्र अधिकम् अतिरिक्तं ततः अन्यत्र गत्वा यत्र न्यूनं तत्र गतिः स्यात् इति प्रसङ्गः उपतिष्ठेत तेन सर्वव्यापकत्वं नश्येत अत एव गम गत्यर्थगयः धातु तत्र गमागमः परमेश्वरस्य व्यापकत्वम् अचिन्त्यशक्ति सम्बन्धात् व्यापकत्वम् अपि और अव्यापकत्वम् अपि सहैव परमेश्वरे भवितुमर्हन्ति यतो हि परमेश्वरस्य शक्तिः अचिन्त्या तत् साधारणेभ्यः बुद्धिगोचरा न सति न भवति किं पुनः परमेश्वर यदि एवमेव स्यात् कर्तुम् अकर्तुम् अन्यथा कर्तुं स्वातन्त्र्यं परमेश्वरस्य न्यस्यात् तर्हि ऐश्वर्यमेव तस्य ऐश्वर्यस्य ऐश्वर्यमेव संकुचितं स्यात् अविधेयत्वं च इति नाम प्रवृत्तिनिमित्तिगुणानां शक्त्यधीनत्वात् इति भावः तो तत्सर्वं परमेश्वरस्य स्वप्रकाशम् आत्मना स्वसंविदाकारतया स्थितस्य परमेश्वरस्य स्वतः न भवन्ति किन्तु परमेश्वर संपृक्तस्य एव परमेश्वरस्य एवं भवति एवं परब्रह्मणः सकलचेतना चेतन वैलक्षण्य प्रयोजक षडङ्गदशा व्ययादि अव्ययादि निखिल मंगल गुण निर्वाहिका शक्ति ही
तर्हि एव प्रदत्तं न खलु कुशलः स्पन्दितुमपि शिवस्थाया शक्तेः तदिदमखिलं ते विलसितम्। तत्र अन्यथा कर्तुं शिवस्य किं भवति अस्य उदाहरणं किञ्चित् कविना दत्तं। हरिं शूलप्रोतं यदगमयदंसावरणतां विधेर्मुण्डं हित्वा यदकुरुतुपात्रं करदले अलञ्चक्रे कण्ठं स्वयमपि गलनेन गिरिशः शिवस्थाया शक्तेः तदिदमखिलं ते विलसितम्। तो एवं अन्यथा कर्तुं परमेश्वरस्य या शक्तिः सा च अचिन्त्य शक्ति संपर्केण अचिन्त्य शक्ति युक्तत्वात् व्यापको अव्यापकः तनुविन्नः अतनुविन्नः सर्वकृत सर्वगः शिवे यत्किमपि ऐश्वर्यजातं भवति तत् शिवस्य सम्भवति। इतः अग्रे श्वः विचारयिष्यामः। अद्य भोविभट्टजिना आगतः। तस्य अद्य स्वामीचरणः परीक्षा आसीत्, तस्मिन्नेव व्यापृतः। किञ्चित् द्वासप्ततितमः श्लोकः उद्घाट्यते। जी स्वामी। इदानीं चिदाकाशस्थिता निर्विकल्पमरीचय एव शक्त्याः करणेन स्पारिताः पूर्णत्वं दधुरिति प्रकर्षं प्रतिपादयन् आह। एकः तात्विकानां मते अस्मदादीनां मते अस्य मन्त्रस्य बहु श्लोकः ये अस्य मन्त्रस्य बहुशास्त्रार्थः प्रवृत्तः। पूषन्नेकर्षे यमसूर्य प्राजापत्य व्यूहरश्मीन् समूह तेजो अत्र विपूर्वकम् ऊह इत्यस्य को अर्थः तेषाम् आचार्येभ्यः व्यूह नाम संप्रसारय समूह नाम ये रामसराई ये सन्ति किम् जी संपदा भगवान स्मरन्ते संपदा समूह व्यूह इति संपूर्वकं विपूर्वकम् अस्य ऊह इति धातोः अर्थः कथं क्रियते? समूह वितर्के संपदा तत् अस्ति एवमस्ति संपदा सम्यक् ऊह्यते प्राप्यते यत्र इति समूहः तद् वह धातु संपदा हाँ वह प्रापणे वह ऊह तर्गणे नहीं वह प्रापणात् तेने संपदा तो संपूर्वकम अर्थः किं भविष्यति और एवं अर्थः संपदा इति संघातार्थः भवति अयम् अर्थः न समूहः इति लोकप्रसिद्ध्या जनसमुदाये संपदा नहीं प्रसारयति अर्थः समीचीनं न वा व्याकरणदिशा समीचीनं प्रसारयति समीचीनं संपदा संप्रसारयति व्याकरणदिशा जी कि संप्रसारयति साधु विस्तारयति संपदा व्यूह हाँ विवाह जी संपदा जी संपदा व्यूहरश्मिन् अस्माकं पक्षे तु संहरयि अर्थः व्यूहरश्मिन् समूह तेजः जी जी तो रश्मीनां संप्रसारेण तेजः कथं समूह्यते तत्र अन्योन्य संपदा सुनारा कि विस्तारा संपदा यदि रश्मीनां विस्तारः तेजः कथं तेजः तु वर्धते एव तेजा वर्धते जी संपदा एवम् अस्माकम् आचार्यैः व्यूहर संपदा ए समूह तो समूह इति तु नास्ति संपदा समूह समूह ये लिंगलकारे समूह समूह यथा यथा संपदा कुशकन्डिकायां कुशान् समूह समूह एकत्रीक्रियता कुशानां समूह एकत्रीकरणे समूह एकत्रीकृतम् हाँ ते एकत्र संवरणमेव कत्पदेणं संवरणमेव वर्णम् इति अर्थः अस्माकं पक्षे व्यूहरश्मि समूह तेजो यत्ते रूपं समूह तेजः तेजं समूह संवर व्यूहरश्मीन् रश्मीन् संवर वेद रश्मीन् समूह तेजो यत्ते रूपं कल्याणतमः पश्यामि यतो हि भगवतः सौन्दर्यस्य सूर्यमण्डलान्तरवर्ती हिरण्मयः पुरुषः तत्र रश्मिभिः निचोलितः
जनैः द्रष्टुं न शक्यते। जी कांपद यत्ते रूपं ते यत् कल्याणतमं रूपं तत् पश्यामि तत् कथं दृष्टिगोचरः यदानीं रश्मयः सम्प्रियन्ते तेजः अपि सम्प्रियते तेन तेजसा यत् रूपं प्रच्छन्नं भवति तत् हिरण्मय तत् यत् लिखितं शास्त्रेषु यत् अपप्रणखाग्रात् तपति स य एषोऽन्तरादित्ये पुरुषः हिरण्मयः तस्य दर्शनं तदानीं भवति। जी जी स्वामी तो एवमेव यदा रश्मयः विसकलिता भवन्ति तदा तासाम् अनन्त्यात् दर्शनं तु न शक्यते अतः तासां समूहः क्रियते एकत्रीकरणं क्रियते एकत्रीकरणम् एव अस्माकम् अर्थः तत्र जी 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 सांप्रदाय व्यूह इत्यस्य अर्थः सम्प्रसारय इति अर्थः विसङ्गतं प्रतीयते। आगमिके अर्थे चिदाकाशे मरीचया जी जी एव शक्त्याकारेण स्फारिताः पूर्णत्वं दधुः अत्र भवति तस्य अनावृतरूपत्वात् न निरोधोऽस्ति करिचित् ओहो जी अनावृतत्वात् नित्यपूर्णत्वात् यत्र यत्र मनो याति तत्र तत्र समाधयः चलित्वा यास्यति कुत्र सर्वं शिवमयं जगत् तो तत्र समूह प्रसृत दशायाम् अपि तत्र किं भवति शिव बहिर्भावः कथमपि न भवति। जी जी तस्मात् शब्दार्थचिन्तासु न सावस्था न या शिव शब्दसु अर्थसु चिन्तासु कापि ईदृशी अवस्था नास्ति या शिव बहिर्भूता स्यात् जी सन तेन स्फारिता पूर्णत्वं दधुः अत्र स्फारितापि पूर्णत्वम् अपि इत्यनेन स्मारितापि पूर्णत्वं दधुः नो चेत् ये प्रकीर्णा विशीर्णाः तत्र अवच्छेदकाय एव भवन्ति पूर्णत्वस्य जी सन पूर्णात् पूर्णम् उदच्यते अत्र पूर्णे इत्यस्मिन् पूर्णत्वे पूर्णे पूर्णं भवति ये अस्मिन् कर्तरि निष्ठा कर्तरि वर्तते जी जी नो पूरी धातुः कर्तरि निष्ठा पूर्णं स्वतः स्वेन पूर्णं जलेन उदञ्चनादि उदञ्चिकादि पूर्णवत् तत्र पूर्णत्वं नास्ति। जी जी पूर्णं ततः पूर्णं जी तत्र पूर्णत्वं शक्त्या करणेन स्फारिताः पूर्णत्वं दधुरिति प्रकर्षं प्रकर्षम् अन्यत्र पूर्यपूरकभावं यथा अन्तःपूर्णं बहिःपूर्णं कुम्भैवारणवे इत्यादिवद् पूर्णत्वं व्यावृत्य प्रसृतदशायाम् अपि पूर्णत्वं ज्ञापयितुम् अग्रिमश्लोकः प्रवृत्तः तत्र उक्तं जी विश्वोन्मेष कलिलावस्थायां देशिकवर्यस्य यावान् प्रसरः विश्वोन्मेषदशायाम् अपि तावात् भवति कथं भवति यतो हि पूर्णम् जी देशिकवर्यस्य दृष्टिः कलिलावस्थायां प्रपञ्चस्य बीजरूपेण अवस्थिता दशायां कश्चित् विस्तारविशेषः न भवति देशिकवर्यस्य परमेश्वरस्य दृष्टिः और यदानीं विश्वोन्मेषदशायां प्रपञ्चस्य प्रसरत दशायां तत्र संकोचः न भवति तावान्नेव देशिकवर्यस्य किं दृष्टेः प्रसरः भवति न दृशुरदृशेन परिरूपो विद्यते अविनाशित्वात् तो तत्र अविनाशित्वम् एव पूर्णत्वं तो तादृशं पूर्णत्वं विश्वप्रसरदशायाम् अपि पूर्णत्वम् एव दधुः इति अन्य इतरेभ्यः प्रकर्षं प्रतिपादयन्नाः निर्विकल्पपरमाम्बराश्रयाः निर्विकल्प परमाम्बराश्रयाः उज्झितेतरपदा तत् उज्झितेतरपदास्तुषस्तव उज्जितेतरपदास्तवः तुषस्तव स्फारिता हि यदि पूर्णतां मधुः स्फारिता हि यदि पूर्णता मधुः सम्भ्रमं जगति बाह्यमीश्वरे सम्भ्रमं जगति बाह्यमीश्वरे तु तव उज्झित इतरपदाः तव त्विषः रश्मयः दीप्तयः प्रकाशः ये निर्विकल्प परमाम्बरम् आश्रयन्ति
यदि ते स्फारिता विश्वोन्मेषदशायां क्षोभं प्राप्ता, क्षोभः प्रसरं प्राप्ता, और यदि पूर्णतां दधुः तो संभ्रमं जगति बाह्यमीश्वरे, बाह्यमीश्वरे तत् किं संभ्रमं जगति बाह्यमीश्वरे, अर्थात बाह्ये ईश्वरे संभ्रमं, तत्र केवलं तत्र ईश्वर अभ्यंतर एव तत्संभ्रमः भवति। तत्र ईश्वरे बाह्य तया बहिर्मुखतया संभ्रमः इति मन्तव्यः। वस्तुतः नितरां प्रसिद्धदशायाम् अपि पूर्णत्वस्य अवच्छेदकत्वं तन्न भवति। तत्र परावाक् इति निर्विकल्प परमाम्बरे आश्रिताः भवति परावाक्, उज्झित इतरपदा तु द्विषस्तव, तव इतरपद उज्झिता या त्विषः, या रश्मयः, सा अर्थात पश्यन्ती दशायां पश्यन्त्यां स्फारिता यदि पूर्णतां स्फारिता मध्यमायां शब्दस्य तत्र शब्दार्थयोः पार्थक्यदशायां यदि एष आसां स्फारः भवति रश्मीनां, यदि पूर्णतां मधु तत्रापि यदि पूर्णता न व्यभिचरति। रुय्यक इत्यस्य अस्माभिः यः उदाहरणं दत्तं तस्य मते परायाः एव विवर्ताः सन्ति। पश्यन्ती मध्यमा और वैखरी दशासु परा एव विवर्तते। तो अतत्वतो अन्यथा परिणामपूर्वकं विवर्तः भवति अत्र परायाः, अत एव पूर्णतायाः संकोचः कथमपि न भवति। बाह्यम् ईश्वरे तत्र पूर्णता यदि पूर्णता मधु तत् केवलं तत्र बाह्याभ्यन्तरकल्पना अतीतत्वात् ईश्वरे पूर्णे संकोचः नैवायाति इत्यस्य तात्पर्यं प्रतीयते। अत्र टीकाकारेण यद् लिखितं, हे शिवे निर्विकल्पे विकल्परहिते परमाम्बरे चिदाकाशे आश्रय स्थितिर्येषां ते तव सम्बन्धिन्यः त्विषः किरणाः मरीचयः कथं भूता इत्याकांक्षायाम् उज्झितं परित्यक्तं तदितर पश्यन्ति मध्यमारूपं पदमाख्यं यैः तैः त्वदीयाः प्रकाशमयूखाः त्वया स्फारिता स्वयमेव स्वस्वातन्त्र्यबलात् जगदात्मना स्फुरणं मास्तिता हि निश्चयेन वाक्यालङ्कारे पूर्णतां मधु प्राप्ताः। यदि पूर्णतां मधु, ये यदि इति ये केवलं वाक्यालङ्कारे वर्तते, तो तत् केवलं जागदात्मना स्फुरिते त्वदात्मके जगति बाह्यत्वम् इति समाकलनं त्वरया कथनं, न तु विचारगाम्भीर्येण। तत्सर्वं केवलं त्वयि एव अस्यां स्थितौ ईश्वरे तद्दशायाम् अधिशयाने आन्तरत्वम्। ईश्वरदशायाम् अधिशयाने ईश्वरो बहिरुन्मेषः, किंचित बहिरुन्मेष ईश्वरः भवति। निमेषवन्तः सदाशिवः, तो शक्तिः यथावत् बहिरुन्मेषदशायाम् अपि किं भवति, सर्वं ममायं विभवः इत्येवं परिजानता, और तत्र क्रमशः भवति आत्मविश्रान्तिः। ईश्वर सदाशिवदशायां भवति अंजसैव, शक्तिपातेनैव तत्र शक्तिपातेन नहि, तत्र अंजसैव भवति, क्रमशः आत्मविश्रान्तिर्न भवति। पूर्णता यावत्तु उभयत्र सामान्य। अस्यां स्थितौ ईश्वरे तद्दशायाम् अधिशयाने आन्तरत्वम्। स्वेच्छया जगदात्मना स्फुरिते त्वदात्मनि जगति बाह्यत्वम् इति समाकलनं त्वरया। तत्र समाकलनं ये अर्थात ये काक्वा अत्र एवं प्रोक्तम्, काक्वा एवं प्रोक्तम् इति व्यङ्ग्येन ईश्वरे यतो हि संभ्रमं जगति बाह्यम् ईश्वरे जगति संभ्रमं यतो हि न भवति, तत् त्वयि एव तत्सर्वं स्फारिता यदि त्वयि पूर्णतां दधु, पूर्णतां यदि पूर्णत्वं त्वयि एव भवति, तर्हि विश्वोन्मेषदशायाम् ईश्वरे तत्र ईश्वरे संभ्रमः, तर्ह्येव ईश्वरे संभ्रमः अर्थात् न स्यात्। तत एव परावागात्मना बहिप्रसर इत्युक्तं। प्रत्यभिज्ञायां चिदात्मा एव हि देवो अन्तरित्यादिना वाक्यपदीये ब्रह्मकाण्डे अपि अंतरसत्ताया ज्ञातृरूपतया उत्प्रेक्षणम्।
अथायमान्तरो ज्ञाता सूक्ष्मेवागात्मनि स्थितः वक्तव्ये स्वस्य रूपस्य शब्दत्वेन विवर्तते। ये प्रथमे तत्र ब्रह्मकाण्डे लिखितम्। अथ अयम् आन्तरो ज्ञात्वा सूक्ष्मेवागात्मनि स्थितः स्वस्य रूपस्य व्यक्तये शब्दत्वेन विवर्तते। तत्र प्रत्यक्षचैतन्यं परावाक् इत्यादीनाम् अत्र प्रसङ्गः। प्रत्यक्षचैतन्यवादी वादिनाः अपि मूलतत्त्वस्य अभ्यन्तरसत्तामेव अङ्गीकुरुत इति न तिरोहितं परीक्षावता। प्रत्यक्षचैतन्यवादिनः तथा चेतनादिगमाः इति मन्ये पातञ्जलाः सन्ति। विज्ञानवादिनः भवन्ति बौद्धादयः। येषां मतेऽपि मूलतत्त्वस्य अभ्यन्तरसत्तामेव अङ्गीकुरुत इति स्पष्टमेव। क्रमदर्शनप्रत्यभिज्ञादर्शनरीत्या तु निरोपादानस्य अर्धजातस्य इच्छाप्रत्यवमर्शरूपस्य जगतो अवभासः स्वभावविलास एव। इदानीं तस्याः शक्तेः नित्यत्वप्रसाधनपूर्वकं व्यवहारोपयोगित्वस्थापनाय स्वातन्त्र्यविजृम्भणरूपायाः कल्पनायाः स्वात्मरूपत्वमेव प्रत्यायितुं प्रक्रमे। चञ्चला तटिदिवाक्रमं परा चञ्चला तटिदिवाक्रमं परा स्पन्दवृत्तिलहरी तवाम्बया स्पन्दवृत्तिलहरी तवाम्बया सोदयात् प्रवृत्तिकल्पनं कल्पनां विना सोदयात् प्रभृतिकल्पनां विना वृत्तिभिर्त्रिसृभिः उज्झिता सकृत्। वृत्तिभिः तिसृभिरुज्झिता सकृत्। ये स्वातंत्र्य विजृंभणा रूपी चंचला तडिदिव अक्रमं परा अस्य अर्थः भवति तडित् भवति तडिद्लेखा तन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णामपूरिकमलानां तव कलां महापदमाटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाहलादलहरी। ये परमाहलादलहरी रूपी या परा प्रासाद रूपिणी या भगवती वर्तते सा चंचला तडिदिव अक्रमं। तडिदिव क्रमं तडित् भवति इत्यनी निमिषता। तलवकारोपनिषदि तत्र भगवत्याः रूपं इत्यनी निमिषत् आ सकृत् विभातो यमात्मा। तो चंचला तत्र चाञ्चल्यम् अत्र भवति स्व प्रकाशात्मना अवस्थाने वैयग्र्यम् अत्र चंचला भवति। तत्र चंचला विरला दुष्टा इत्यादि भक्त्या अत्र प्रसङ्गः नास्ति। स्पन्दवृत्तिलहरी या तव स्पन्दवृत्तिलहरी सा उदयात् प्रतीयतः स्पन्दवृत्तिः कुतः उदेति स्पन्दवृत्त्या लहरी उदेति न उदयात् प्रभृति कल्पनां विना अर्थात् कल्पना भवति अत्र विकल्पादीनां राहित्येन विकल्पं विना वृत्तिभिः बिना वृत्तिभिः त्रिसृभिः उज्झिता सकृत् सा सकृदेव उदयति। सकृत् विभातो यमात्मा सा वृत्तिः सकृतेव उदयति। अस्यैव इत्यनी निमिषत् आ इति तल्वकारे और स्पंद तत्र सौन्दर्यलहर्यां तडिल्लेखा तन्वीं तपनशशि वैश्वानरमयीम् इति अस्य व्याख्यानावसरे भगवत्याः एवं विधः रूपं जीवन्मुक्त्यर्थं शक्ति और भगवत्याः लादिनी शक्त्येः आराधना शक्त्येः ध्यानार्थम् एवं विधं रूपं ध्येयम् इति आचार्याणाम् आगमरहस्यम् अत्र वर्तते। तो उक्तं रूपं भवादिकात् धातोः कर्तरीयचि डापि अम्बार्थ नत्योर् ह्रस्वा तत्तडिल्लेखा तत्र अम्ब पश्यन् तत्र अम्ब इत्यस्य तडिदिव विद्युदिव एव अस्य अर्थः कृतम्। और लोकप्रसिद्धलहरी क्रियाशक्ति अक्रमं तत्र क्रमाणाम् अभावः तडिल्लेखा मूलाधारे अतीव पुष्टा भवति। विज्ञानभैरवे उपायः वर्तते। मूलाधारे तीव्रा ध्यायते सा एव उपरि गच्छन्तीं कृशतां प्राप्नोति। और तत्र तडिल्लेखा वत् तन्वी सहस्रारे द्वादशान्ते वा भवति। तादृश्याः भगवत्याः स्वरूपम् अस्मिन् अग्रे निरूप्यते। तादृशीं भगवतीं स्तौति महाकविः।
ओम नमो हम पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावास प्रणम्यन्ते प्रणम्यन्ते। प्रमन्ते स्वामिपद नैवेद्यते स्वामिपद किञ्चित् नैवेद्यते सर्वमहाभागान् तत्र विषयाः लेखनीयाः तथा अहं पत्रं सज्जीकृत्य जनेभ्यः प्रेषयामि स्वामिपद। शोभन निमंत्रण पत्रम ये काष्कीये आगन्तुं शक्नुवन्ति किं ये कुलपति महाभाग यही दर्शनम् अद्य ते मया प्रार्थित अद्य विश्वविद्यालये आगतवन्तः मया तेषां तद्दिने पितॄणां किमपि पितृमहोदयानां किं वार्षिकं समापयितं स्वामिपद। अतः ते वदन्ति अहं स्वामिपदानां प्रणामं कृत्वा मत्पक्षतः निवेदनं कर्तव्यम् अतः तत् कार्यातिशयं जातम् अतः गन्तुं संस्थान इत्यस्य कुलपति बर्खेड़ी महोदय सोऽपि विज्ञः यदि अत्र सम्भवति तर्हि तान् प्रार्थये स्वामिपद। हाँ ये भवतां कुलपति महोदय तु उपस्थास्य ते भविष्यन् स्वामिपद ते भविष्यन् पाण्डे महोदय मे प्रार्थिता ते अपि स्वीकृतिं दत्तवन्तः। विषयाः किञ्चित् विशिष्ट आचार्य विषयाश्च स्वामिपद सर्वमहाभाग ये ग्रन्थाः अस्माभिः अधीयन्ते गतवर्षे अस्मिन्नेव सत्रे ये विषयाः अस्माभिः अधीताः यद् शिवार्गमणिदीपिका चितगणचन्द्रिकायाः कश्चित् भागः अस्य पूर्वम् अस्माभिः प्रपञ्च शारदातिलकं प्रपञ्चसारः और किमासीत् शिवमणि जी को ये प्रांत स्वामी जी बोलेंगे आप लिख लेना बाद में पश्चात स्वामी जी से तो संक्षेपेण येषु एव ग्रन्थेषु कश्चित् अन्यतमं विषयं स्वीकृत्य तस्य 15 पत्राणि लेखनीय। जी स्वामिपद जी स्वामिपद। अच्छा अहं सर्वमहाभागानि एक वाक्यं कृत्वा तत् करिष्ये स्वामिपदः। जी प्रणम्यन्ते स्वामिपद। नारायण प्रणम्यन्ते।